श्री गुरुभ्यो नमः। वागीशाद्या सुमनसः सर्वार्थानामुपक्रमे यं नत्वा कृतकृत्याः स्युः तं नमामि गजाननं। गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुः साक्षात् परं ब्रह्म तस्मै श्री गुरवे नमः। द्वितीयाध्यायस्य प्रथमम् अधिकरणम्। अस्मिन् अधिकरणे वर्णकद्वयं वर्तते। क्वचित् ग्रन्थेषु अधिकरणद्वयरूपेणैव रचना कृता वर्तते। प्रतिपदाधिकरणम् इति एकम् अधिकरणम्, एवं भावार्थाधिकरणम् इति एकम् अधिकरणम्। इति अधिकरणद्वयं पृथक् रचितं दृश्यते। परन्तु अस्मिन् ग्रन्थे तत्र वर्णकद्वयम् इति निर्णीय ग्रन्थः प्रवर्तते। प्रथमं वर्णकं प्रतिपदाधिकरणे यः विषयः निरूपितः स एव। एवं भावार्थाधिकरणे यः विषयः निरूपितः सः द्वितीयवर्णके वर्तते इति अत्र किञ्चित् वैलक्षण्यं दृश्यते। आदौ ग्रन्थकारः पूर्वाध्यायेन सह अस्य अध्यायस्य का सङ्गतिः अस्ति इति निरूपयति। अध्यायस्य इत्यस्य अध्याये निरूप्यमानविषयस्य इत्यभिप्रायः। पूर्वस्मिन् अध्याये प्रमाणानि निरूपितानि, तदनन्तरम् अधुना प्रमेयः धर्मः निरूप्यते। सः धर्मः एकः उत अनेकः विभिन्नः इति संशयं प्रदर्श्य तत्र धर्मः विभिन्नः वर्तते, अर्थात् दर्शपूर्णमासापेक्षया प्रयाजः भिन्नः एव इति तत्र भेदः, धर्मभेदः, कर्मभेदः अस्मिन् अध्याये निरूप्यते। तथा च पूर्वाधिकरणे निरूपितस्य विषयस्य अस्य च कः सम्बन्धः अस्ति, अस्मिन् अधिकरणे निरूप्यमानस्य विषयस्य च कः सम्बन्धः अस्ति, द्वयोः का सङ्गतिः इति आदौ निरूप्यते। प्रमाणमुपजीव्यत्वात् प्रथमेऽध्याय ईरितं मानाधीनस्य धर्मस्य द्वितीये भेद उच्यते इति अनेन श्लोकेन सङ्गतिः निरूपिता। का सङ्गतिः अस्ति पश्यन्तु। प्रमाणम् उपजीव्यम् अर्थात् प्रमाण निरूपणं विना प्रमेय निरूपणं कर्तुं न शक्यते। प्रमाणेन किल अस्माभिः प्रमेयः अवगम्यते, अत एव मानाधीना मेयसिद्धिः इत्यपि पूर्वं पठितम् अस्माभिः। तथा च प्रमाण निरूपणेन एव प्रमेय निरूपणं कर्तुं शक्यते इत्यस्ति। अतः प्रमाणम् उपजीव्य प्रमेयः तिष्ठति इति तु वयमेव जानीमः। अत्र पूर्वस्मिन् अध्याये विधिः, अर्थवादः, मन्त्रः, स्मृतिः, आचारः, नामधेयम्, अनन्तरं वाक्यशेषः, सामर्थ्यम् इति अष्टौ प्रमाणानि धर्मे वर्तन्ते इति निरूपितानि। तस्य निरूपणानन्तरम् अधुना प्रमेयः धर्मः, तत्रापि धर्मः एकः वा अनेकः वा इति अत्र निरूप्यते। तस्मात् पूर्वाध्यायेन सह अस्य अध्यायस्य उपजीव्य उपजीवक भाव संगतिः अस्ति इति अस्मिन् श्लोके निरूप्यते। प्रमाणम् उपजीव्यत्वात् प्रथमे अध्याये ईरितं निरूपितं। किं निरूपितं? प्रमाणं तत् आदौ निरूपितं। ततः मानाधीनस्य धर्मस्य, प्रमाणाधीनस्य प्रमेयस्य, प्रकृतस्थले प्रमेयः धर्मः एव, तस्य धर्मस्य द्वितीये अध्याये भेदः उच्यते, धर्मस्य भेदः उच्यते इति अन्वयः। अनेन श्लोकेन प्रथम द्वितीययोः अध्याययोः पूर्वोत्तरभावः उपपादितः वर्तते। इतः परम्
अधिकरणे विद्यमानाः श्लोकाः पठ्यन्ते। द्वितीयाध्यायस्य प्रथमे पादे प्रथमाधिकरणे प्रथमं वर्णकम् आरचयति। विधिवाक्ये पदैः सर्वैः अपूर्वं प्रतिपाद्यते। प्रत्येकमथवैकेन सर्वैस्तत्प्रतिपादनं फलान्वयित्वात् सर्वेषां प्रधानान्वयलाभतः लाघवादेकबोध्यत्वं तच्छेषस्तु पदान्तरम्। अनयोः श्लोकयोः अर्थः उच्यते। विधिवाक्यम् अदृष्टार्थम् अखिलम् अत्र उदाहरणम्। एकं विधिवाक्यं स्वीकुर्मः। यदाह्नेजो ओष्टाकपालोमावास्यायां च पौर्णमास्यां च अच्युतो भवति इति वाक्यं स्वीकुर्मः चेत् अस्मिन् वाक्ये बहूनि पदानि वर्तन्ते। किञ्चित् पदं द्रव्यं प्रतिपादयति, किञ्चित् पदं देवतां बोधयति, अन्यत् किञ्चित् पदं क्रियां बोधयति, अर्थात् फलजनक व्यापारं बोधयति धात्वर्थः। एवं अन्यः कश्चन प्रत्ययः आख्यात प्रत्ययः भावनां बोधयति, अन्यः प्रत्ययः विधि प्रत्ययः शाब्दी भावनां बोधयति। इत्येवं रूपेण एकस्मिन्नेव वाक्ये बहूनि अनेक पदार्थ प्रतिपादकानि पदानि वर्तन्ते एकस्मिन्नेव वाक्ये। अत्र कः संशयः इत्युक्ते वाक्ये विद्यमानेषु पदेषु किं पदम् अपूर्व प्रतिपादकम् इति संशयः। अपूर्वम् अत्र किम् अस्ति तत् प्रतिपादकत्वं वा कस्यचित् पदस्य कथं भवितुमर्हति इति चेत् पश्यन्तु, द्रव्यं वा भवतु, धात्वर्थः क्रिया वा भवतु, अन्यः वा पदार्थः भवतु, यः कोऽपि कश्चन पदार्थः फलं प्रति साधनं चेत् सः पदार्थः फलपर्यन्तं तिष्ठति न वा इति आलोचनीयम्। उदाहरणतया द्रव्यं फलं प्रति साधनम् इति स्वीकृत्य आलोचनां कुर्मः चेत् द्रव्यं स्वर्गरूपं फलं जनयति इति यदि स्वीक्रियेत तर्हि स्वर्गोत्पत्तिपर्यन्तम् इदं द्रव्यं तिष्ठेत्। अन्यथा स्वर्गं प्रति इदं द्रव्यं कारणम् इति वक्तुं न शक्यते। लोके तथैव किल अस्माभिः अनुभूयते। यत् कार्यं प्रति यत् कारणम् इत्युच्यते तत् कारणं कार्योत्पत्तिप्राक्षणपर्यन्तं तिष्ठत्येव, अन्यथा तत् तादृशकार्यं प्रति कारणं न भवति इति लोके अस्माभिः दृश्यते एव। तदनुगुणम् अत्रापि तथैव चिन्तनीयं वर्तते। वयं तु सिद्धान्तं जानीमः, धात्वर्थः एव फलं प्रति साधनमिति जानीमः। कुतः पूर्वम् अस्माभिः ग्रन्थेषु अयं विषयः दृष्टः, परन्तु कश्चन न जानाति इति चिन्तयतु। तस्य दृष्ट्या अधुना विचारः क्रियते इति स्वीकृत्य विचारः कर्तव्यः। तदानीं द्रव्यं फलं प्रति स्वर्गरूपफलं प्रति साधनं भवति वा, धात्वर्थः वा, देवता वा, कालः वा इति एतावता निर्णयः न जातः। तर्हि द्रव्यं चेत् स्वर्गं प्रति साधनं, तर्हि तेन द्रव्येण स्वर्गोत्पत्तिपर्यन्तं स्थातव्यं वर्तते इति स्थितिः। परन्तु न तिष्ठति। कुतः? द्रव्यं नश्यति इति लौकिकदृष्ट्या उच्यते। अत्रापि प्रयोगे पश्यन्तु, द्रव्यस्य प्रक्षेपः अग्नौ क्रियते, तदानीं तद् भस्म भवति, तर्हि तद्द्रव्यं नष्टम् इति स्पष्टं ज्ञायते। तदनन्तरं यदि धात्वर्थः फलं प्रति साधनं, तदानीमपि ईदृशी एव स्थितिः। कुतः? धात्वर्थः कः अस्ति? व्यापारः, क्रिया, शरीरनिष्ठा चेष्टा, सापि क्षणिका एव, नश्यत्येव। तस्मात् यः कोऽपि पदार्थः भवतु, सर्वेषां विनाशित्वादेव वाक्ये प्रतिपादितानां
पदार्थानां विनाशित्वादेव श्रुत्या बोधितं फल साधनत्वं न संगच्छति इति स्थितिः। परन्तु श्रुत्या अत्र साधनत्वं बोधितं विहितस्य पदार्थस्य, तर्हि श्रुतिबोधित साधनत्व करणत्व उपपत्त्यर्थम् अस्माभिः मध्ये कश्चन व्यापारः कल्प्यते। सः व्यापारः कीदृशः भवेत्? अवश्यं श्रुत्या साधनत्वेन यत् विहितं वर्तते तस्मात् जायते व्यापारः इति अङ्गीकर्तव्यम्। एवं स्वर्गोत्पत्ति पर्यन्तं सः स्थायी भवति, तिष्ठति इत्यपि अङ्गीकर्तव्यम्। कुतः? यदि अपूर्वम् इति मध्ये किञ्चित् कल्प्यते व्यापारत्वेन, सः साधनात् न जातः किन्तु स्वयमेव अस्ति इति किमपि उच्यते चेत् तदेव फलं प्रति कारणं भवेत्। अतः मध्ये व्यापार रूपेण यः पदार्थः कल्प्यते सः पदार्थः साधनत्वेन विहितं यत् तस्मादेव जायते इत्यङ्गीकर्तव्यम्। अतएव तज्जन्यत्वे सति तज्जन्यजनकत्वं व्यापारत्वम् इति लक्षणमपि उक्तम्। तज्जन्यत्वे सति अर्थात् साधनत्वेन विहितस्य विहितः पदार्थः कोऽपि यागः वा भवतु द्रव्यं वा तद् अग्रे एव तस्य निरूपणं क्रियते इति कृत्वा अधुना सिद्धान्तः यः अस्ति धात्वर्थः एव साधनमिति सः नोच्यते। कश्चन पदार्थः तर्हि तज्जन्यत्वे सति साधनत्वेन विहित पदार्थजन्यत्वे सति तस्मात् अपूर्वं जातम् इत्यर्थः। तज्जन्यजनकत्वम् अधुना तत्पदेन पुनः साधनत्वेन विहितः यः पदार्थः स एव गृह्यते। तज्जन्यं फलं स्वर्गादिफलं तज्जनकत्वं व्यापारे। तथा च तज्जन्यत्वे सति साधनत्वेन विहित पदार्थजन्यत्वे सति अधुना जन्यत्वं कुत्र वर्तते? अपूर्वे व्यापारे। तज्जन्यजनकत्वम् इति द्वितीयं दलमुच्यते। तत्पदेन साधनत्वेन विहितं द्रव्यं वा धात्वर्थः वा यः कोऽपि तज्जन्य इत्यनेन स्वर्गः उच्यते। तज्जनकत्वं नाम स्वर्गादिजनकत्वम् अपूर्वे। इदमेव व्यापारलक्षणम् इति शास्त्रे निरूप्यते। तथा च अधुना यद् विवरणं कृतं तेन कः लाभः इत्युक्ते अपूर्व साधनत्वेन यः पदार्थः विहितः द्रव्यं वा धात्वर्थः वा यः कोऽपि स एव पदार्थः अपूर्वस्यापि जनकः इति एतावता फलितम्। अयं विषयः सम्यक् गृहीतः किल? इदं किमर्थम् आरब्धम्? अनेन विचारेण किं फलितम् इति। अयं विषयः स्पष्टः अवगतः वा? गृहीतः। तर्हि अधुना किम् अवगतम् इत्युक्ते फलजनकं यत् साधनं तदेव अपूर्वजनकम् इति एतावता फलितं वर्तते। तथा च पश्यन्तु, एकस्मिन् विधिवाक्ये बहवः पदार्थाः उपस्थिताः वर्तन्ते। तेषु कश्चित् पदार्थः फलं प्रति साधनं भवति, कश्चित् अथवा अधुना सर्वे पदार्थाः इत्येव चिन्तयन्तु। सर्वेपि पदार्थाः फलं प्रति साधनानि भवन्ति। तर्हि तान्येव अपूर्वं प्रत्यपि जनकानि इति अर्थः फलितः पूर्वपक्षानुसारेण। अत्रैव प्रश्नः वस्तुगत्या कः प्रश्नः? वाक्ये विद्यमानानि बहूनि पदानि तेषां ये अर्थाः द्रव्यं कालः देवता धात्वर्थः इति ते सर्वेपि पदार्थाः फलं प्रति कारणानि वा अथवा विद्यमानेषु पदार्थेषु एकः कश्चन पदार्थः फलं प्रति साधनं वा इति संशयः। तदानीं पूर्वपक्षी किं कथयति? वाक्ये यानि पदानि वर्तन्ते बहूनि, तेषां च ये अर्थाः वर्तन्ते ते सर्वेपि अर्थाः फलजनकाः एव। तर्हि अर्थात् किम् आयातम् इत्युक्ते सर्वेपि पदार्थाः अपूर्वजनकाः। तर्हि तादृश
अपूर्वजनक पदार्थ बोधकानि यानि पदानि वर्तन्ते तानि सर्वाण्यपि अधुना अपूर्व प्रतिपादकानि पदानि इति फलितम्। तर्हि अन्ततो गत्वा पश्यन्तु, अपूर्व प्रतिपादकानि पदानि सर्वाणि वा अथवा अपूर्व प्रतिपादकं पदम् एकं वा इति संशयः अन्ततो गत्वा समुत्पन्नः। अत्र पूर्वपक्षः कः वर्तते? अपूर्व प्रतिपादकानि सर्वाणि पदानि। अस्य अर्थः कः? वाक्ये पदैः बोध्यमानाः बहवः पदार्थाः अपूर्वं प्रति साधनानि चेत्, सर्वेपि पदार्थाः अपूर्वं प्रति साधनानि चेत् तदानीं सर्वाण्यपि पदानि अपूर्व प्रतिपादकानि भवन्ति इत्यर्थः। पूर्वपक्षानुसारेण पूर्वपक्षमतम् इदमेव। यदि सिद्धान्ते चिन्त्यते एकः एव पदार्थः फलं प्रति साधनं, तर्हि किम् आयातम्? एकः एव पदार्थः अपूर्वं प्रत्यपि कारणं जनकं भवति। तर्हि तादृश एकः यः पदार्थः वर्तते फलजनकम् अपूर्वजनकं च, तादृश पदार्थबोधकं यत् पदं तत् एकमेव पदम् अपूर्व प्रतिपादकम् इति सिद्धान्तः। इति अधिकरण स्वरूपस्य संग्रहः मया अधुना उक्तः। अधुना पंक्त्यनुसारेण विषयः पठ्यते। विधिवाक्यम् अदृष्टार्थम् अखिलम् अत्र उदाहरणं विषयः अस्मिन् अधिकरणे। तत्र विधिवाक्ये यावन्ति पदानि सन्ति तानि सर्वाणि क्रियाकारक संबन्धम् अनादृत्य प्रत्येकम् अपूर्वस्य प्रतिपादकानि। अत्र विधिवाक्ये यावन्ति पदानि सन्ति तानि सर्वाणि अपूर्वस्य प्रतिपादकानि इति पंक्त्या यः विषयः अस्माभिः अधुना पठितः स एव पंक्त्यर्थः अयमेव अधुना अस्माभिः दृष्टः। मध्ये कश्चन अंशः वर्तते, क्रियाकारक संबन्धम् अनादृत्य इति। अयं भागः अधुना वक्तव्यः, प्रतिपादनीयः वर्तते। अस्मिन् भागे किम् उच्यते इत्युक्ते पश्यन्तु, सिद्धान्तानुसारेण सर्वेषां पदार्थानां मुख्य विशेष्यभूत भावनायाम् आर्थी भावनायाम् इति मीमांसा शास्त्रानुसारेण नवीनानां मतं, प्राचीनानां तु शाब्दी भावनायां सर्वेषां पदार्थानाम् अन्वयः उच्यते। यथा वा नैयायिकानां मते प्रथमान्तार्थे अन्य पदार्थानां सर्वेषाम् अन्वयः कुतः? प्रथमान्तार्थस्यैव मुख्य विशेष्यत्वात् इति निरूप्यते। एवं रूपेण वैयाकरणानां मते धात्वर्थ व्यापारे सर्वेषां पदार्थानाम् अन्वयः। तद्वत् मीमांसकानां मते आख्यातार्थ आर्थी भावनायां वा शाब्दी भावनायां वा अन्ततो गत्वा भावनायां सर्वेषां पदार्थानाम् अन्वयः। तथा च पश्यन्तु, अधुना पूर्वक्षी किं कथयति? सर्वेषामपि सर्वेषाम् इत्युक्ते सर्वेषां पदानां फलप्रतिपादकत्वमेव। तथा च किं जातं? सर्वेषामपि मुख्यविशेष्यत्वं सम्पादितं, न तु कैश्चित् किं मुख्यविशेष्यम् आर्थी भावना अथवा शाब्दी भावना इति स्वीकृत्य तत्र सर्वेषां पदार्थानाम् अन्वयः इत्यादिकं किमपि नास्ति। तथा च परस्परम् अन्वयः अपि नापेक्षितः, साक्षात् फलबोधकत्वमेव सर्वेषां पदानाम् इति। तथा च किं जातम् इत्युक्ते, क्रियाकारक संबन्धम् अनादृत्य प्रत्येकम् अपूर्वस्य प्रतिपादकानि। पश्यन्तु, यदि अस्माभिः सामान्यतया अपि द्रष्टुं शक्यते, रामः काष्ठेन ओदनं पचति इति वाक्यं स्वीक्रियते। चिन्तयतु, पचति इत्यत्र धात्वर्थः यः पाकः तत्र कर्तृत्वेन रामस्य अन्वयः, करणत्वेन काष्ठस्य अन्वयः, कर्मत्वेन ओदनस्य अन्वयः इत्येव किल अन्वयः उच्यते। तर्हि पश्यन्तु, कारकता संबन्धेन एतेषां पदार्थानां व्यापारे अन्वयः उच्यते। लोके तथैव किल चिन्त्यते। तर्हि अत्र परस्पर अन्वयः अस्ति। व्यापारे कारकता संबन्धेन अन्य पदार्थानाम् अन्वयः अस्ति। मुख्य विशेष्यत्वं
वैयाकरणमतानुसारेण अत्र व्यापारः धात्वर्थः पाकः एवमस्ति रीतिः। परन्तु अधुना सर्वेषामपि पदार्थानां स्वर्गादिफलजनकत्वात् सर्वेषामपि मुख्यत्वम् अस्ति एव। तथा च क्रियाकारकसम्बन्धम् अनादृत्य अविगणय्य त्यक्त्वा इत्यर्थः प्रत्येकम् अपूर्वस्य प्रतिपादकानि पदानि वर्तन्ते वाक्ये विद्यमानानि इति पङ्क्तेः अर्थः। कुतः कुतः एवं क्वचित् मुख्यविशेष्य अन्वयः आदौ अनन्तरं तस्य मुख्यविशेष्यस्य पदार्थस्य अन्यत्र अन्वयः वा अथवा तस्यैव प्राधान्यम् इति व्यवहारः यः अस्ति सः कुतः न आद्रियते प्रकृतस्थले इति चेत् सर्वेषामपि पदबोधितपदार्थानां मुख्यान्वयः अपेक्षणीयः। तस्य अभिप्रायः कः पश्यन्तु। यदि व्यापारे सर्वेषाम् अन्वयः तर्हि व्यापारस्यैव मुख्यविशेष्यत्वं न तु अन्येषां कर्त्रादिकारकाणां मुख्यत्वं नास्ति। तेषां तु विशेषणत्वमेव उपसर्जनत्वमेव इति भवति। परन्तु यदि साक्षात् फलबोधकत्वं फलजनकपदार्थबोधकत्वं पदानां तर्हि सर्वेषां कुत्र अन्वयः कुत्र सम्बन्धः इत्युक्ते फले सम्बन्धः। तर्हि सर्वाण्यपि पदानि फलसाधनबोधकानि जातानि इति कृत्वा मुख्यान्वयलाभः भवति पदार्थानाम्। अतः एतादृश मुख्यार्थलाभाय मुख्यार्थ अन्वयलाभाय फलरूप मुख्यार्थ अन्वयलाभाय क्रियाकारक संबंधः अत्र न आद्रियते इति उत्तरं दीयते। कुतः इति प्रश्नः अपूर्वस्य फलत्वेन सर्वेषां पदानां फलान्वयित्वात्। अधुना कश्चन प्रश्नः अपूर्व प्रतिपादन अभावे अपि क्रियाकारकयोः परस्पर अन्वयः अस्त्येव इति चेत् पर्यन्तं प्रश्नः। कः प्रश्नः? अपूर्व प्रतिपादन अभावेपि अपूर्व प्रतिपादनम् अस्ति इति निरूपितं, तथा अपूर्व प्रतिपादनं नास्ति चेदपि क्रियाकारकयोः परस्पर अन्वयः अस्त्येव। पश्यन्तु, अपूर्व प्रतिपादनम् अस्ति न वा तत् त्यज्यताम्। अधुना अस्माभिरपि किं चिन्तितं? लौकिकं किञ्चित् दृष्टान्तं प्रदर्श्य अत्र पश्यन्तु सर्वेषां कारकत्वेन व्यापारे अन्वयः इत्येव किल उक्तं। तर्हि परस्पर अन्वयः अस्ति एव। अपूर्व प्रतिपादने वा तत् अभावे वा परस्पर अन्वयः अस्त्येव इति प्रश्नः क्रियते। अपूर्व प्रतिपादन अभावे अपि क्रियाकारकयोः परस्पर अन्वयः अस्त्येव। लोके तथैव दृश्यते इति चेत् सत्यं तथैव, तथापि प्रधानान्वयः लभ्येत। अस्माभिः उक्तरीत्या इत्युक्ते पूर्वपक्षरीत्या प्रधानान्वयः लभ्यते इति कृत्वा सर्वाण्यपि पदानि अपूर्वजनकपदार्थबोधकान्येव इति पूर्वपक्षी कथयति। फलं हि प्रधानं पुरुषार्थतया साध्यमानत्वात् अत्र अपरोपि कश्चन प्रश्नः अस्माभिरेव वक्तव्यः प्रष्टव्यः। कः प्रश्नः? किमर्थं तथा फलप्रतिपादनमेव फलजनकप्रतिपादनमेव सर्वेषां शब्दानाम् इति चेत् फलमेव मुख्यं। कुतः तदेव मुख्यम् इति चेत् सः पुरुषार्थः स्वर्गः किमर्थम् अपेक्षितः इति प्रष्टुं शक्यते वा? सः पुरुषार्थः अस्ति, पुरुषैः सर्वैः अपि अर्थ्यते तत्, अतः एव तद् मुख्यम् इति पूर्वपक्षी कथयति। फलं हि प्रधानं पुरुषार्थतया साध्यमानत्वात् इति एतावत्पर्यन्तं पूर्वपक्षः। सिद्धान्तः अधुना उच्यते अपूर्वस्य अत्यन्तम् अदृष्टत्वात् एककल्पनया एव वाक्यस्य उपपत्तौ अनेककल्पने गौरवं स्यात्। अपूर्वम् इति मध्ये कश्चन व्यापारः कल्प्यते, तत् समीचीनं, तद् अपेक्षितम्। अन्यथा धात्वर्थस्य वा अन्यस्य वा
फलजनकत्वं न सिद्ध्यति, अतः तद् अवश्यं कल्पनीयमेव। परन्तु एकमेव अपूर्वं कल्प्यते चेत् अलम्, तेनैव कार्यनिर्वाहः भवति। कार्यनिर्वाहो नाम प्रकृतस्थले कः अस्ति इत्युक्ते श्रुत्या अर्थात् वेदेन विधिना धात्वर्थस्य साधनत्वं फलसाधनत्वं बोधितम्। उदाहरणतया दर्शपूर्णमासाभ्यां स्वर्गकामो यजेत इति विहितं। तत्र स्वर्गोद्देशेन साधनत्वेन दर्शपूर्णमासो विहितौ। तृतीयया तद् अवगम्यते। दर्शपूर्णमासाभ्याम् इत्यत्र तृतीया अस्ति। उद्भिदा यजेत, सोमेन यजेत इत्यादिष्वपि करणत्वं साक्षात् विधिना बोधितं तत्तत् कर्मणा। अतः श्रुत्या बोधित करणत्व निर्वाहाय अस्माभिः मध्ये व्यापारः कश्चन कल्प्यते। अस्माभिः कल्प्यते इत्युक्ते श्रुतिवाक्य अन्यथानुपपत्या तत् कल्प्यते। अर्थापत्तिः अत्र प्रमाणं भवति। तथा च तादृश प्रमाणेन अपूर्वं कल्पितं तत् सम्यक् अस्ति, परन्तु तत् एकमेव कल्प्यताम्। कुतः एकमेव कल्प्यताम् इत्युक्ते तत्र आग्रहः नास्ति, एकमेव कल्पनीयम् इति। परन्तु तेनैव कार्यनिर्वाहः भवति चेत् नूतनानां पदार्थानाम् अपूर्वपदार्थानां कल्पनं व्यर्थम्। कुतः गौरवं भवति। एकेनैव कार्यसिद्धौ पुनः अनेककल्पनं किमर्थम् इति लाघवं विचिन्त्य अत्र एकस्यैव पदार्थस्य फले जननीये मध्ये व्यापारं यदस्ति, व्यापार अपूर्वं, तस्य जनकत्वमपि कल्प्यते। पश्यन्तु, अपूर्वस्य अत्यन्तम् अदृष्टत्वात् स च पदार्थः न लोके दृश्यमानः पदार्थः अस्माभिः श्रुत अर्थापत्या कल्प्यते। अतः अत्यन्तम् अदृष्टत्वात् एककल्पनया एव वाक्यस्य उपपत्तौ इत्यस्य तात्पर्यं किम् इत्युक्ते वाक्येन विधिवाक्येन कर्मणां साधनत्वं बोधितं, स्वर्गसाधनत्वं बोधितं। तादृश साधनत्वं यथा उपपद्यते तथा कल्प्यते अस्माभिः। तत् एकस्य फलजनकत्वं कल्प्यते चेदलं। तदेव अत्र वाक्यस्य उपपत्तौ इति उक्तं। वाक्यस्य उपपत्तौ इत्यस्य अयमेव अभिप्रायः। उपपत्तौ अनेककल्पने, अनेकपदार्थानां फलजनकत्वकल्पने गौरवं स्यात्। तस्मात् एकमेव अपूर्वम् एकेन प्रतिपाद्यते। तथा च किं जातम् इत्युक्ते एकस्यैव पदार्थस्य फलजनकत्वं साधितं चेत् वाक्ये विद्यमानानि बहूनि पदानि वर्तन्ते चेदपि, यद्यपि वर्तन्ते एतानि पदानि, तेषु एकमेव पदं फलजनक पदार्थ बोधकम् इत्यायातम्। तर्हि किम् अवगतम् अनेन? फलजनकं यत् तदेव अपूर्वजनकम् इत्यपि अस्माभिः चिन्तितं। तर्हि अपूर्व प्रतिपादकमपि एकमेव पदम् अधुना। अर्थात् फलजनकः यः पदार्थः, तत् बोधकः यः शब्दः, तत् बोधकं यत् पदम् एकं पदं, तदेव पदम् अपूर्वजनक पदार्थ बोधकं तथा च अपूर्व प्रतिपादकं पदं तद् एकमेव इति फलितम्। सिद्धान्तरीत्या वक्तव्यं चेत् अग्रिमाधिकरणे निरूप्यते तत् एकः पदार्थः कः इति, भावार्थाधिकरणे धात्वर्थः एव। तथा च सिद्धान्ते किं निरूप्यते इत्युक्ते फलजनकः यः धात्वर्थः, तद्बोधकं यत् पदम्, आख्यातान्तं पदं, तदेव पदम् अपूर्व प्रतिपादकम् इति अयमेव सिद्धान्तः। पश्यन्तु, तस्मात् एकमेव अपूर्वम् एकेन शब्देन प्रतिपाद्यते। तर्हि विधिवाक्ये विद्यमानानाम् अन्येषां पदानां का गतिः इति चेत् पदान्तरं फलजनकः यः पदार्थः धात्वर्थः, तत् अपेक्षित साधक साधन बोधकम्। पश्यन्तु, यदाग्नेयवाक्ये आग्नेयपदं द्रव्यं बोधयति, अग्निदेवताकं द्रव्यं पुरोडाशं बोधयति इति चेत् तद्द्रव्यबोधकं पदं किं करोति? फलजनकः अर्थात् अपूर्वजनकः यः पदार्थः यागः, तत् साधनं यद्द्रव्यं
तं तद्द्रव्यं बोधयति आज्ञेयपदम् तदेव अत्र उच्यते पदान्तरं तु तच्छेषतया तदङ्गतया अन्वेति क्वचित् द्रव्यं साधनत्वेन अन्वेति कालः अधिकरणत्वेन अन्वेति इत्येवं रूपेण तत्र तत्र विद्यमानं पदम् अपेक्षित अर्थबोधकं वर्तते एतावता अयं विषयः निश्चितः ततः परं ननु यस्य पदस्य अर्थः अपूर्वस्य कल्पकः तत्पदार्थस्य फलसाधनतया फलं प्रति उपादेयत्व विधेयत्व गुणत्वानि अभ्युपगन्तव्यानि अधुना अन्यः कश्चन विषयः विचार्यते कः विषयः तत्र पीठिका एवं वक्तव्या वर्तते अधुनैव किञ्चित् उक्तं किम् उक्तं सिद्धान्तः यः अस्ति तदेव आधारीकृत्य अस्माभिः चिन्त्यते चेत् स्पष्टं भवति अग्रिमाधिकरणमपि आलोच्य अधुना सिद्धान्तः अत्रैव उच्यते फलं प्रति कारणं साधनं किम् इत्युक्तं धात्वर्थः तादृश धात्वर्थस्य यत् साधनं द्रव्यं तद्बोधयति आज्ञेयपदं तादृश धात्वर्थस्य यत् अधिकरणं कालः तादृश कालं बोधयति पौर्णमा आज्ञेय वाक्ये विद्यमान पौर्णमासी पदम् इत्येवं रूपेण वर्तते तर्हि पश्यन्तु फलं प्रति यदा चिन्त्यते तदानीं धात्वर्थः साधनं द्रव्यं प्रति यदा चिन्त्यते तदानीं धात्वर्थः उद्देश्यं भवति तर्हि एकस्यैव धात्वर्थस्य किञ्चित् प्रति साधनत्वं किञ्चित् प्रति उद्देश्यत्वम् इति विरुद्ध धर्मद्वयम् एकत्र भवति इति दोषः आपाद्यते पूर्वपक्षिणा तत्र विरुद्ध त्रिकद्वयम् इति अस्माभिः पूर्वमेव किञ्चित् पठितम् उद्देश्यत्वम् अनुवाद्यत्वं प्राधान्यम् इदम् एकं त्रिकम् एवमेव विधेयत्वम् उपादेयत्वं गुणत्वम् इति एकं त्रिकम् अपरं त्रिकम् तत्र प्रथमं यत् त्रिकम् उक्तं तद् यत्र अस्ति तत्र द्वितीयं त्रिकं यद् निरूपितं तद् न भवति अर्थात् पश्यन्तु अग्निहोत्रं जुहुयात् स्वर्गकामः इत्यस्मिन् वाक्ये पश्यन्तु स्वर्गः साध्यं फलं चेत् तत्र उद्देश्यत्वम् अनुवाद्यत्वं प्राधान्यं भवति एवमेव अग्निहोत्र होमे अर्थात् साधनीभूतः यः होमः तस्मिन् होमे विधेयत्वं गुणत्वम् उपादेयत्वम् इति इदं त्रिकं तत्र भवति अतः उभयोः त्रिकयोः भिन्नाधिकरणत्वमेव वक्तव्यम् इति नियमः परन्तु अधुना यद् वाक्यम् अस्माभिः पठितं पदान्तरं तु तच्छेषतयान्वेति इति तत् केवलं पश्यामश्चेत् किं भवति एकस्मिन्नेव धात्वर्थे विरुद्धत्रिकद्वयम् अस्ति इतीव भाति इति पूर्वपक्षी उक्त्वा अयं दोषः वर्तते इति प्रतिपादयति आदौ एकत्रैव विरुद्धत्रिकद्वयं वर्तते इति दोषं वक्तुं तत्र पंक्तिं प्रदर्शयति ननु इत्यारभ्य यस्य पदस्य अर्थः अपूर्वस्य कल्पकः अर्थात् आख्यातान्त पदार्थ आख्यातान्तं यत् पदं तस्य अर्थः धात्वर्थः स एव अपूर्वजनकः तत्पदार्थस्य फलसाधनतया फलं प्रति उपादेयत्व विधेयत्व गुणत्वानि अभ्युपगन्तव्यानि अंगीकर्तव्यानि इत्यर्थः तथा तस्यैव धात्वर्थस्य शेषभूत द्रव्यादि पदान्तरार्थं प्रति उद्देश्यत्व अनुवाद्यत्व प्रधानत्वानामपि प्राप्तत्वात् विरुद्ध त्रिकद्वय आपत्तिः इति चेत् एतावत्पर्यन्तं प्रश्नः मयैवं तथा नास्ति कुतः नास्ति इत्युक्ते एकेन वाक्येन प्रतिपादिते अर्थे एतादृश विरुद्ध त्रिकद्वयम् अस्ति चेदेव दोषः भिन्नेन वाक्येन एकः एव अर्थः प्रतिपादितः चेत् तत्र विरुद्ध त्रिकद्वयम् अस्ति चेदपि क्लेशो नास्ति उदाहरणं किञ्चित् पश्यामः अग्निहोत्रं जुहोति इति वाक्यं स्वीकुर्मः अग्निहोत्रं जुहुयात् स्वर्गकामः इति वा तत्र स्वर्गरूप फले साध्यत्वम् अनन्तरं
उद्देश्यत्वं प्राधान्यं वर्तते। एवमेव धात्वर्थे अग्निहोत्र होमे विधेयत्वं गुणत्वं उपादेयत्वं वर्तते। अग्रिमं वाक्यं पश्यामः, दध्ना जुहोति इति। तत्र जुहोति इत्यत्र हु धातुना स एव अग्निहोत्र होमः अनूद्यते। अनूद्य तत्र दधि द्रव्यत्वेन विधीयते। तर्हि पश्यन्तु, अत्र अग्निहोत्र होमः अधुना उद्देश्यं वर्तते। तथा च तत्र पूर्वं स्वर्गरूपफले ये धर्माः आसन् उद्देश्यत्वादि तत् अत्र वर्तते अधुना होमे। अग्निहोत्र होमे अधुना किमस्ति? दध्ना जुहोति इत्यस्मिन् वाक्ये उद्देश्यत्वम्, अनुवाद्यत्वं, प्राधान्यं, दधनि उपादेयत्वं, विधेयत्वं, गुणत्वम् इति त्रिकं वर्तते। तर्हि पश्यन्तु, एकः एव पदार्थः, होमः न भिन्नः। अग्निहोत्रं जुहुयात् स्वर्गकामः इत्यस्मिन् वाक्ये यः होमः उक्तः स एव होमः दध्ना जुहोति इत्यत्रापि उच्यते। तस्मिन् धात्वर्थे अग्निहोत्र होमे अधुना विरुद्ध त्रिकद्वयम् अस्ति इति न मन्तव्यम्। कुतः? यद्यपि पदार्थः एकः समानः अथापि भिन्नवाक्येन बोधितः इति कृत्वा तादृशस्थले दोषः नास्ति। इदं किमर्थं तथा उच्यते इत्युक्ते, यत्रापि आग्नेयवाक्ये विशिष्टविधानं क्रियते तत्र आदौ धात्वर्थस्य करणत्वेन अन्वयः निरूप्यते। तदनन्तरं पार्ष्टिकबोधवेलायां, पार्ष्टिकबोधः इत्युक्ते विशेषणविधिः कल्प्यते। तदानीमेव द्रव्यस्य धात्वर्थे अन्वयः। अर्थात् आग्नेयेन यागः पुरोडाशयागः भावयेत्। आग्नेयेन पुरोडाशद्रव्येन निर्दिष्टः यागः कर्तव्यः इत्यर्थः स्वीक्रियते। तर्हि यद्यपि स एव यागः, परन्तु भिन्नेन वाक्येन कल्पित विशेषण विधिना बोधितः इति कृत्वा एकस्मिन्नेव काले एकेन वाक्येन बोधिते एव पदार्थे विरुद्धत्रिकद्वयं नास्ति। अयं विषयः सम्यक् बोधनीयः वर्तते, सम्यक् स्मर्तव्यः विषयः वर्तते इति इदम् एकम् उत्तरं। ग्रन्थकारैस्तु अन्यादिशं किञ्चित् उत्तरम् उच्यते। अन्यादिशम् इत्युक्ते अन्यद् उदाहरणं स्वीकृत्य उद्भिदा यजेत पशुकामः इति स्वीकृतं तैः उदाहरणत्वेन। अतः तत्र वाक्यवत् क्लेशो नास्ति, विशिष्टविधिर्नास्ति, तत्र द्रव्यं न विधीयते इति कृत्वा कथम् अन्वयः? एकदा एव प्राथमिकबोधवेलायामेव द्रव्यादीनामपि धात्वर्थे अन्वयः वा इत्यादि विचारः एव नास्ति। कुतः? तत्र धात्वर्थः एकः एव फलोद्देशेन विधीयते। अग्निहोत्रं जुहुयात् स्वर्गकामः इतिवत्। तत्र पश्यन्तु, उद्भिदा यजेत पशुकामः इत्यत्र उद्भित् शब्देन द्रव्यं न विधीयते, किन्तु तत् पदं कर्म नामधेयम् इत्युक्तं। तर्हि तत्र द्रव्यमेव नास्ति, एकस्यैव धात्वर्थस्य फलोद्देशेन विधानं क्रियते इति कृत्वा तत्र विरुद्धत्रिकद्वय आपत्तिरेव नास्ति इति उच्यते। उद्भिदा यजेत पशुकामः, तत्र शेनेन अभिचरन् यजेत इत्यत्रापि शेन शब्दस्य कर्मनामधेयत्वं निरूपितं, न तु द्रव्यबोधकत्वम् इति कृत्वा तत्रापि धात्वर्थः एकः एव फलोद्देशेन विधीयते इति कृत्वा तत्र धात्वर्थस्य उद्देश्यत्वादीनाम् आपत्तिरेव नास्ति। इत्यादौ उद्भिदादिशब्दानां नामत्वेन अन्वये सति यागसाधनवाचित्व अभावेन यजतौ उद्देश्यत्वादि त्रिक आपादकत्व अभावात् यागसाधनीभूत द्रव्यादीनां निरूपितत्वाभावात् तत्र यागसाधनीभूत द्रव्यं न निर्दिष्टं, विद्यमानम् उद्भित् पदं कर्मनामधेयमिति उक्तम्। अतः यागसाधनवाचित्व अभावेन उद्भिदादि शब्दानां यजतौ उद्देश्यत्वादि त्रिक आपादकत्व अभावात्। इदम् उदाहरणं क्व संगच्छते इत्युक्ते यत्र उत्पत्तिवाक्ये द्रव्यादीनां निर्देशो नास्ति तत्र यदाज्ञेयादि सदृशवाक्यानां विषये तु अस्माभिः अधुना यत् चिन्तितं तद्वत् चिन्तनीयं। तत्रापि विरुद्धत्रिकद्वय आपत्तिः न भवति। कुतः? विशेषणविधिः अग्रे कल्प्यते। श्रूयमाणविधौ तु सर्वेषां पदार्थानां भावनायामेव अन्वयः, न तु यागे अन्वयः।
सर्वेषामपि पदार्थानाम् आदौ भावनायामेव अन्वयः, पश्चात् पार्ष्टिकबोधवेलायां यागेन स्वर्गं भावयेत्, द्रव्येण यागं भावयेत् इत्यन्वयः भिन्नेन कल्पितविधिना क्रियते इत्यतः क्लेशो नास्ति। तस्मात् मध्ये ननु इत्यारभ्य अवान्तरविचारः अस्माभिः अस्मिन् अधिकरणे क्रियमाणः विचारः कः अस्ति? अपूर्वप्रतिपादकं पदम् एकं न वा इति तदत्र निगमयति। तस्मात् एकमेव पदम् अपूर्वप्रतिपादकम् इति। अत्र कश्चन अवान्तरप्रश्नः, न च धर्मभेदचिन्तां प्रस्तुतां परित्यज्य किमिति अपूर्वं चिन्त्यते इति वाच्यम्। अस्मिन् अध्याये धर्मभेदः अर्थात् यागः सर्वोपि एकः एव वा भिन्नः या विभिन्नः वर्तते वा इत्येव अस्मिन् अध्याये चिन्तनीयम् इति उक्तं। परन्तु अधुना अपूर्वविषये विचारः क्रियते। किमर्थः अयं विचारः? अतः प्रस्तुतां परित्यज्य यादृशं विचारं करोमि इति प्रतिज्ञातं तत् परित्यज्य किमित्यपूर्वं चिन्त्यते इति न प्रष्टव्यं। कुतः? अपूर्वस्यैव धर्मत्वात् इति आपाततः अस्मिन् ग्रन्थे उच्यते। अपूर्वस्य धर्मत्वम् अस्मिन् शास्त्रे न अङ्गीक्रियते। वार्तिक एतत् अस्य ग्रन्थस्य प्राक्तनाः ये ग्रन्थाः तत्रापि तथा न अङ्गीकृतं। वार्तिकादौ अपि अपूर्वजनकः यः पदार्थः यागः स एव इति निरूपितं। लोके यः यागम् अनुतिष्ठति तमेव दृष्ट्वा सर्वे धार्मिकः अयम् इति वदन्ति इति प्रदर्श्य, तर्हि धार्मिकः इत्यस्य अर्थः कः? धर्मानुष्ठाता। तर्हि धर्मः कः? अनुष्ठीयमानः यागः एव। तस्मात् किञ्च धर्मः क्षरति कीर्तनाद् इत्यादौ अपि नाश्यत्वं तस्य निरूपितम्। अपूर्वं चेत् तद् नित्यं भवति इति किल वक्तव्यम्। अन्यादृश तत्र बह्व्यः युक्तयः वर्तन्ते। अस्माभिः अवगन्तव्यः विषयः कः अस्ति इत्युक्ते अत्र अपूर्वं धर्मः इति आपाततः उक्तम्। अस्मिन् शास्त्रे तथा न अङ्गीक्रियते। धर्मः अनुष्ठेयः यः यागादिः वर्तते स एव धर्मः, न तु अपूर्वं। लोके एवं व्यवहारः दृश्यते किल। कार्यस्य यत् कारणं तत् कारणं दृष्ट्वा तदेव कार्यमित्यपि उच्यते। कार्यम् अन्यत् भवति, अथापि कारणस्य महिमानं बोधयितुम् इदमेव कार्यं वर्तते इति उच्यते। लोके तथा व्यवहारः दृश्यते। तादृशरीत्या अत्र व्यवहारः वर्तते, न तु अपूर्वं धर्मः इति शास्त्रसम्मतं नास्ति। अत्र अपूर्वस्यैव धर्मत्वादिति आपादतः उक्तम्। अत एव यज्ञेन यज्ञमयजन्त देवाः इत्यत्र यज्ञशब्दस्यैव साधनत्वम् इति बहु अत्र उपन्यस्तं वर्तते वार्तिकादौ। अत्र ज्ञातव्यः अयमेव विषयः। अपूर्वम् इति तु शास्त्रसम्मतः विषयः नास्ति। कुतः? अस्मिन्नेव ग्रन्थे वर्तते इति कृत्वा इदमेव स्वीकर्तव्यम् इति आग्रहः न कर्तव्यः। आपाततः सामान्यतया उक्तम् इति चिन्तनीयम्। एतावता इदम् अधिकरणं निरूपितम्। अत्र श्लोकार्थः उच्यते। विधिवाक्ये विद्यमानैः पदैः सर्वैः अपूर्वं प्रतिपाद्यते, प्रत्येकम् अपूर्वं प्रतिपाद्यते अथवा एकेन इति संशयः। तत्र पूर्वपक्षः उच्यते सर्वैः तत्प्रतिपादनं, सर्वैः पदैः अपूर्व प्रतिपादनं। कुतः? फलान्वयित्वात् सर्वेषां प्रधानान्वयलाभतः। प्रधानान्वयः लभ्यते तदानीमेव। फलप्रतिपादनम् अङ्गीक्रियते चेदेव प्रधानान्वयः लभ्यते इति पूर्वपक्षयुक्तिः उक्ता। अधुना सिद्धान्तः उच्यते आदौ युक्तिः लाघवात्। लाघवं कथम्? एकेनैव पदार्थेन फलजनक अपूर्वे उत्पादनीये सति किमर्थं सर्वेषां तद् अङ्गीकारः इति लाघवं तत्र प्रदर्श्यते। लाघवात् एकबोध्यत्वम्, एकपदबोध्यत्वम् इत्यर्थः। तर्हि वाक्ये विद्यमानानि अन्यानि पदानि किं कुर्वन्ति? तच्छेषस्तु पदान्तरं, पदान्तरं तच्छेषं बोधयति। फलसाधनीभूत
धात्वर्थ साधन द्रव्यादि बोधयति इत्यर्थः तच्छेषस्तु पदान्तरम् इति इदम् अधिकरणम् अत्र समाप्यते। वागीशाद्या सुमनसः सर्वार्थानामुपक्रमे यं नत्वा कृतकृत्याः स्युः तं नमामि गजाननं। गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुः साक्षात् परं ब्रह्म तस्मै श्री गुरवे